श्री हनुमान अष्टोत्तरशतनाम स्तोत्रम्। नारद उवाच सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः। नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा। रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय। हनुमान् अंजना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरी केसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः। दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः। तीर्णाभिकपिराजश्च कपियूथपरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः। कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगः। पाञ्चाल्ययुधवाह सञ्जातः सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः। पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः। दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेत्ता च सांख्यशास्त्रस्य दूषकः।
द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगाः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागराः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मना यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं माहात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपिरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसम्पन्नः
सर्वज्ञो ज्ञानदोत्तमः मोक्ष प्राणो महावेगः शब्दशास्त्रार्थ विशारद बुद्धिमान लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहन रूपश्च संजीवाचल भेदकः कपीनाम प्राणदाता च लक्ष्मण प्राणरक्षकः रामपाद समीपस्थो लोहितास्यो महाहनुः राम संदेश कर्ता च भरतानंदवर्धनः रामाभिषेक लोकस्य राम कार्य धुरंधरः कुंती गर्भ समुत्पन्नो भीमो भीम पराक्रमः लाक्षाग्रहद विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पांडुपुत्रो धनंजय सहायवान् बकासुरवधो युक्तस्तद्ग्राम परिरक्षकः भिक्षाहाररतो नित्यं कुलालक्ष्य गृहमध्यगः पांचाल युद्धवाह संजात सम्मोदो बहुकांतिमान् विराट नगरे गूढ़चरः कीचकमर्दनः दुर्योधन निहंता च जरासंध विमर्दनः सौगंधिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यास शिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगम विभेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्र प्रणेता च वेदव्यासमतानुगाः पूर्णानंद पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतार जाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादी ध्वांत चंद्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कंजनेत्राय ते नमः दिव्यरूपाय शांताय नमस्ते यतिरूपिणे स्वानंदस्थ वासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्य पितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोग विनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रह निवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा
रमामाह यद् दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय। हनुमान् अंजना पुत्रो वायुसूनुर्महाबलः। रामदूतो हरिश्रेष्ठः शूरी केसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान्। महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः। ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः। मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यः शोकवननाशकः। मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः। दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः। दशास्य सललापपरो लङ्कापुरविदाहकः। तीर्णाभिकपिराजश्च कपियूथपरञ्जकः। चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः। कौम्पीनकुण्डलधरः कनकागदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः। बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः। लाक्षागृहविनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान्। बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालक्षगृहमध्यगः। पाञ्चाल्ययुधवाह सञ्जातः सम्मोदो बहुकान्तिमान्। विराटनगरे गूढचरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धविमर्दनः। सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः। पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः। दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः। बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः। द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः। पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः। इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं। मुदा परमया युक्तः स्तोतुं समुपचक्रमे। रामावतारजाताय हनुमद्रूपिणे नमः। वासुदेवस्य भक्ताय भीमसेनाय ते नमः। वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च। दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः। गुरुराजाय धन्याय कञ्जनेत्राय ते नमः। दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे। स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः। अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः। अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः। परिक्रम्य विनिर्यातो
वासुदेवं हरिं स्मरान् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनाः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं माहात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपिरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तः
तद्ग्राम परिरक्षकाः भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगाः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनाः दुर्योधननिहन्ता च जरासन्धविमर्दनाः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकाः बौद्धगमविभेता च सांख्यशास्त्रस्य दूषकाः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगाः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागराः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतां मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्दस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मना यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः नैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो
यः शोकवननाशकः मन्त्री पुत्रहरो वीरः पश्चसेनाग्रममर्दनाः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययाः दशास्य सललापपरो लङ्कापुरविदाहकाः तीर्णाभिकपिराजश्च कपियूथपिरञ्जकाः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकाः कौम्पीनकुण्डलधरः कनकागदभूषणाः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमाः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जयसहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्षगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगाः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागराः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मजा इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन्
देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा। रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय। हनुमान् अंजना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरी केसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जातः सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च
दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः। गुरुराजाय धन्याय कञ्जनेत्राय ते नमः। दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे। स्वानन्दस्तवासुदेवाय सच्चिताय नमो नमः। अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः। अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन्। अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मना। यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते। सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते। राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः। भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते। आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान्। यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम्। सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत्। यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता। स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया। वायोरंसावतरणं माहात्म्यं सर्वकामदां। वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम्। इति पृष्टो नारदेन ब्रह्मालोकपितामहः। नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां। प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने। यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं। विष्णुना लोकनाथेन रामायै कथितं पुरा। रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय। हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः। रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान्। महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः। ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः। मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यः शोकवननाशकः। मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः। दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः। दशास्य सललापपरो लङ्कापुरविदाहकः। तीर्णाभिकपिराजश्च कपियूथपिरञ्जकः। चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः। कौम्पीनकुण्डलधरः कनकागदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः। बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च
रामकार्यधुरन्धरः कुन्ती गर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेत्ता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः
पुण्यः श्रीराम किङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपिरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्दस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते
आयुरारोग्यम ऐश्वर्यम बलम कीर्तिम लभेत पुमान्। यः पठेद वायुचरितं भक्त्या परमया युतः सर्वज्ञान समायुक्तः शयाति परमं पदाम्। सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता। स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां। वदम मे विस्तराद ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः। नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने। यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रामायै कथितं पुरा। रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय। हनुमान् अंजना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरी केसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यः शोकवननाशकः। मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः। दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः। दशास्य सललापपरो लङ्कापुरविदाहकः। तीर्णाभिकपिराजश्च कपियूथपरञ्जकः। चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः। कौम्पीनकुण्डलधरः कनकागदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः। बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः। लाक्षागृहविनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान्। बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालक्षगृहमध्यगः। पाञ्चाल्ययुधवाह सञ्जातः सम्मोदो बहुकान्तिमान्। विराटनगरे गूढचरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धविमर्दनः। सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः। पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः।
दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविभेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगाः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागराः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतां मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादी ध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मना यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतां विष्णुना लोकनाथेन रामायै कथितं पुरा रमा मामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजनापुत्रो वायुशूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरीकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपिरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः
कनकागदभूषणाः सर्वशास्त्रसम्पन्नः सर्वज्ञो ज्ञानदोत्तमाः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्ष्यगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः शयाति परमं पदाम् सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत् यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापाघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायोरंसावतरणं महात्म्यं सर्वकामदां वदम मे विस्तराद् ब्रह्मन् देवगुह्यमनोत्तमाम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परां प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यश्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा ब्रह्मोवाच इदं रहस्यं पापाघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन
रामायै कथितं पुरा रमामाह यद् दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापाघ्नं श्रद्धया हृदि धारय हनुमान् अंजना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः शूरी केसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्रह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यः शोकवननाशकः मन्त्रीपुत्रहरो वीरः पश्चसेनाग्रममर्दनः दशकण्ठसुतघ्नश्च ब्रह्माशास्त्रवशगो व्ययः दशास्य सललापपरो लङ्कापुरविदाहकः तीर्णाभिकपिराजश्च कपियूथपरञ्जकः चूडामणिप्रदाता च श्रीवशयः प्रियदर्शकः कौम्पीनकुण्डलधरः कनकागदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मोक्षप्राणो महावेगः शब्दशास्त्रार्थविशारदः बुद्धिमान् लोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनाम प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधो युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालक्षगृहमध्यगः पाञ्चाल्ययुधवाह सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धगमविवेता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दपूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वयोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार करत्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्धस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्राह्मणं नारदो मुनिः परिक्रम्य विनिर्यातो
वासुदेवं हरिं स्मरन् अष्टोत्तरशतं देव्यं वायुशूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते सर्वरोगविनुर्मुक्तः सर्वपापैर्न लिप्यते राजवंशस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तश्च प्रज्ञावृद्धिश्च जायते आयुरारोग्यम् ऐश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेद् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्।